नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। इको यणचि एचो यवा यावः वान्तो य प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवय्ये च छन्दसि एकः पूर्वपरयोः अन्तादिवच्च षत्वतुकोरसिद्धः आद्गुणः वृद्धिरेचि एत्येधत्युट्सु आटश्च उपसर्गादृति धातौ वासुप्यापि शलेः औतोंशसोः एङि पररूपम् ओमाङोश्च उस्य पदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्त्यस्य तु वा नित्यमाम्रेडिते डाचि अकस्सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नः पुंसि नादिचि दीर्घाज्जसि च वाच्छन्दसि अमि पूर्वः सम्प्रसारणाच्च एङः पदान्तादति ङसिङसोश्च ऋत उत् ख्यत्यात् परस्य अतोरोरप्लुतादप्लुते हषि च। लघुसिद्धान्तकौमुद्याम् अत्सन्धिप्रकरणे स्मः। अत्र आदौ यण् सन्धिः अयादिसन्धिश्च अधीतः यत्र एकस्यैव वर्णस्य आदेशः भवति। ततः परम् एकः पूर्वपरयोः इत्यधिकारे एकादेशसन्धयः यत्र पूर्वपरयोः एकः आदेशः विधीयते ते सन्धयः अस्माभिः अधीयमानाः सन्ति। तत्र गुणसन्धिः दृष्टः, वृद्धिसन्धेः सूत्रद्वयं दृष्टम्। गुणः इति व्याकरणशास्त्रस्य काचित् संज्ञा, अदेङ्गुणः इति संज्ञासूत्रम्। अत् एङ् अत् तपरः अकारः अतः ह्रस्वः अकारः गुणसंज्ञकः भवति। त् एङ् तात् परः तपरः एङ् अतः दीर्घः ह्रस्वः अकारः दीर्घौ ए ओ एतेषां गुणः इति संज्ञा व्याकरणशास्त्रे भवति। आद्गुणः इति सूत्रेण अवर्णादचिपरे पूर्वपरयोः एकः गुणः आदेशः भवति। तत्र आन्तरतम्यात् अवर्णाद् इवर्णे परे एकारः, अवर्णाद् उवर्णे परे ओकारः, अवर्णाद् ऋवर्णे परे आकारः गुणः आदेशः भवति। स च उरण्रपरः ऋकारस्य स्थाने विधीयते इत्यतः रेफपरः अर् इति आदेशः भवति। तत्र वस्तुतः सः गुणादेशः एव। एवमेव अवर्णाद् लकारे परे अल् इति आदेशः, तत्रापि गुणः अकारः लपरः भवति। उरण्रपरः इति सूत्रम् उभयत्र उपयुज्यते। ततः वृद्धिसंज्ञा अपि दृष्टा। वृद्धिरादैच् इति सूत्रेण आकारः ऐच् एतेषां वृद्धिः इति संज्ञा भवति। आकारः दीर्घः एव। त् ऐच् इत्यत्र तपरस्तत्कालस्य इत्यनेन दीर्घयोः ऐकार औकारयोः ग्रहणम्। आ ऐ औ इति वृद्धिः, अ ए ओ इति गुणः इति संज्ञाद्वयम् अत्यन्तं मुख्यं व्याकरणे। न केवलम् अत्र गुणसन्धिः वृद्धिसन्धिः इत्येव न, बहुत्र गुणः वृद्धिः इत्यस्य उपयोगः भवति। विशिष्य धातुरूपाणां तिङन्तरूपाणां कृदन्तरूपाणां च निर्माणे गुणः वृद्धिः इति अत्यन्तं मुख्यं कार्यं भवति। तद्धितेषु अपि आदिवृद्धिः इत्युच्यते। दशरथस्य अपत्यं दाशरथिः, कुन्त्याः अपत्यं कौन्तेयः, विनतायाः अपत्यं वैनतेयः। आदिवृद्धिः आ ऐ औ। दशरथ इत्यत्र अकारः अस्ति चेत् दा आकारः भवति वृद्धिः। एवम् इकारस्य स्थाने ऐकारः वृद्धिः, विनता वैनतेय इत्यादि। एवं कुन्ती कु उकारस्य स्थाने औकारः
आदिवृद्धिः इति तद्धितेषु उपयुज्यते, कृदन्तेषु वृद्धिः गुणः भवति, तिङन्तरूपेषु अपि भवति। वृद्धि संधि विधायकं सूत्रं तु वृद्धिरेचि। अवर्णाद् एचि परे वृद्धिः भवति, अकाराद् एकारे ऐकारे वा परे ऐकारः, एवम् ओकारे औकारे वा परे औकारादेशः। वृद्धिसन्धेः मुख्यं सूत्रम् इदं भवति वृद्धिरेचि इति। ततः परम् अन्यदेकं सूत्रम् अधीतं वृद्धिसन्धि विधायकम् एत्येधत्यूट्सु इति। अत्र अवर्णात् एजाद्योः एत्येधत्योः ऊठि च परे पूर्वपरयोः वृद्धिः एकादेशः भवति इति सूत्रार्थः। अवर्णः भवति, ततः एति इत्यनेन इण् धातुरूपम्, इण् गतौ इति धातुः, तस्य एजादिरूपम् एति, एषि, एमि इत्यादि। एवमेव एधति इत्यनेन एध् धातोः रूपं विवक्ष्यते। ऊठ् इति कश्चित् आदेशः, वाह ऊठ् इत्यनेन वाह् इत्यस्य वकारस्य स्थाने ऊठ् आदेशः भवति। अन्यत्रापि ऊठ् भवति, किन्तु इदानीम् अस्मिन् स्तरे वयं यद्यदुदाहरणं पश्यामः तत्र ऊह् इति भवति। वाह इत्यत्र वकारस्य स्थाने ऊठ् आदेशे कृते ऊह् इति भवति। अवर्णाद् ऊकारे परे औकारः भवति इति एतेधत्यूट्सु इत्यस्य उदाहरणम्। अत्र उपैति, उपैधते, पृष्ठौहः इति मुख्यम् उदाहरणत्रयं प्रदर्श्यते। तत्र पृष्ठ ऊहः इत्यत्र गुणः भवेत्, तं बाधित्वा वृद्धिः भवति। उप एति उप एधते इत्यत्र तु वृद्धिरेव भवति किल, किमर्थमिदं सूत्रम् इति प्रश्नः आसीत्। तस्य उत्तरं ज्ञातुं ततः पूर्वमपि उत्सर्गापवादव्यवस्थायाः विषये अस्माभिः किञ्चित् ज्ञातव्यं भवति। पीठिका एव उत्सर्गापवादव्यवस्था इति व्याकरणशास्त्रे बहु मुख्यं, सर्वत्र उपयुज्यते। तस्य विषये सर्वमपि इदानीमेव अवगन्तुं न शक्यते। अधुनैव वदामि। पीठिकारूपेण उत्सर्गः नाम कः, अपवादः नाम कः इति किञ्चित् ज्ञात्वा अग्रे गच्छामः। यथा यथा वयम् अग्रे गच्छामः तथा तद्विषये अधिकं ज्ञायते। इदानीं विशिष्य स्वरसन्धिषु कीदृशी उत्सर्गापवादव्यवस्था अस्ति इति अद्यतनवर्गे पश्यामः। उत्सर्गः अपवादः इति पदद्वयम् अस्ति। उत्सर्गः इत्युक्ते सामान्यसूत्रं, जनरल रूल इति यदुच्यते सः उत्सर्गः इति शास्त्रे कथ्यते। एवम् अपवादः विशेषसूत्रम्, an exception इति सामान्यतः उच्यते। आङ्ग्लभाषया वक्तव्यं चेत् exception general rule इति उच्यते। तत्र शास्त्रीयदृष्ट्या यदा पश्यामः एतदेकं वाक्यम् उच्यते, येन नाप्राप्ते यो विधिरारभ्यते स तस्य बाधको भवति। येन न अप्राप्ते, सो प्राप्तं प्राप्नोति इत्यस्य अर्थं वयं जानीमः। सो अप्लाइस्, सो देयर इज अ पॉसिबिलिटी ऑफ एप्लिकेशन। अप्राप्त इत्युक्ते तत्र प्राप्तेः अवकाशः नास्ति इत्यर्थः। न अप्राप्ते इति पुनः नै, इट इज अ डबल नेगेशन, नै द्वयं। न प्राप्तम् अप्राप्तम् इति एकवारं नै अस्ति इत्युक्ते न प्राप्नोति, कस्यचित् सूत्रस्य प्राप्तेः संभवः नास्ति इत्यर्थः। पुनः न अप्राप्ते इति नै द्वयम् अस्ति। अ डबल नेगेशन इज फॉर एम्फसिस। सो अवश्य प्राप्ते इत्यर्थः। येन नाप्राप्ते इत्यस्य अवश्य प्राप्ते यो विधिरारभ्यते स तस्य बाधको भवति इति अर्थः। कः अर्थः इति अग्रे जानीमः। इदानीं गुणः अस्ति, वृद्धिः अस्ति। गुणः
आद् गुणः इति सूत्रेण किमुच्यते? अवर्णाद् अचिपरे गुणः। यत्र यत्र अवर्णः अस्ति तदनन्तरं कश्चित् अज्वर्णः अस्ति तत्र गुणः भवति इति आद्गुणः इति सूत्रेण उच्यते। अवर्णाद् एचि परे वृद्धिः भवति इति वृद्धिरेचि इति सूत्रेण उच्यते। अवर्णः अस्ति अग्रे एच् वर्णः अस्ति चेत् वृद्धिः भवति इति। इदानीं किमस्ति? यत्र यत्र वयं वृद्धिं कर्तुं प्रयत्नं कुर्मः, अर्थात् यत्र यत्र वृद्धेः अवकाशः अस्ति, अवर्णः एच् इति अस्ति, तत्र सर्वत्रापि गुणस्य अवश्यप्राप्तिः अस्ति। येन न अप्राप्ते अवश्यप्राप्ते अर्थात् सर्वत्र गुणः अवश्यं भवति इति स्थितौ तत्र वृद्धिः भवति इति पुनः उच्यते। सः बाधकः अपवादः भवति इत्यर्थः। उदाहरणं पश्यामः। कृष्ण एकत्वम् इत्यस्ति। अवर्णात् एचि परे वृद्धिः इति वृद्धेः सम्भवः अस्ति। सः एच् अच् अपि अस्ति. So this is the concept of subsets. We will see in the next slide. Tatra set the nimitta of a particular operation A is a subset of the nimittas of another operation. That is when we have this, right? So ach asti, achaha ekaha amshaha eva h, right? So h is a part of ach. Yatra yatra h asti tatra ach eva. अतः सर्वत्रापि गुणस्य अवश्यप्राप्तिः अस्ति. गंगा ओघः एवं यत्र यत्र वृद्धिः तत्र सर्वत्रापि गुणस्य प्राप्तिः अस्ति. It is not a converse relation. तद्विरुद्धं न, अर्थात् गुणप्रदेशे वृद्धेः अवश्यप्राप्तिः नास्ति. यथा उप इन्द्रः इत्युक्ते तत्र अवर्णात् अच् एव परतः अस्ति, एच् नास्ति. अतः एतादृशस्थले वृद्धेः अवकाशः नास्ति, केवलं गुणस्य अवकाशः अस्ति. किन्तु एतादृशस्थलेषु यत्र यत्र वृद्धेः अवकाशः अस्ति तत्र गुणस्य अपि अवकाशः अस्ति. स्वातन्त्र्येण वृद्धेः स्थानं न विद्यते. एतदेव उत्सर्ग अपवादस्य डेफिनेशन अथवा लक्षणम् इति यदुक्तं। येन न अप्राप्ते गुणे अवश्यप्राप्ते वृद्धिः विधीयते, अतः वृद्धिः गुणस्य बाधकः अथवा अपवादः इत्युच्यते. So if we look at the same thing, तदेव गुणापवादः. वृद्धिरेचि इत्युक्त्वा गुणापवादः इति प्रथमं वाक्यम् उच्यते. कः अर्थः? उत्सर्गः अस्ति, अवर्णाद् अचिपरे गुणः भवति इति तस्य अन्तः. So there is a subset of this condition which is a plus h. Yatra vruddhirechi iti sutrena vruddhyadeshah vidhiyate. So there is a bigger set which is the utsarga. Completely within that set we have a subset of nimitta in which we have a different operation which is vruddhi. This is called apavada. So this is the definition of apavada technically. So if there is a possibility of at least one case where vruddhi can operate independently, यत्र गुणस्य सम्भवः नास्ति इति एकम् अपि उदाहरणम् अस्ति चेत् सः अपवादः इति न कथ्यते. तत्र निरवकाशत्वम् अपवादस्य बीजम्. अवकाशः प्राप्ते तस्य प्रवृत्ति सम्भवः नास्ति. So niravakasha, basically vruddhi does not have any space of its own where there is no guna. So the space of vruddhi is completely within the space of guna. That is called niravakasha. Niravakashatvam apavadasya bijam.
एतादृशं कार्यम् अथवा एतादृशं सूत्रम् अपवादः इति कथ्यते. उत्सर्गः अपवादः. That is the basic understanding of utsarga and apavada. Okay. इदानीम् एकस्य उत्सर्गस्य एकः एव अपवादः इति नास्ति. उत्सर्गः अपवादः इति वदामः तत्र एकस्यैव उत्सर्गस्य बहूनि अपवादसूत्राणि भवितुम् अर्हन्ति. यथा अत्रैव अवर्णाद् अचिपरे गुणः इति उक्तम्. तत्र अवर्णात् एचिपरे वृद्धिः इति एकः अपवादः. अवर्णात् अवर्णे परे, सो अ प्लस अ, तत्र सवर्णदीर्घः भवति, सः अपरः अपवादः. सो इट इज नॉट अ वन ऑन वन. उत्सर्गः चेत् एकः एव अपवादः इति न. सो अवर्णाद् अचिपरे गुणः इति सामान्य नियमः. तत्र मध्ये एचिपरे वृद्धिः भवति, अकारे परे सवर्णदीर्घः भवति, अन्ये अपि अपवादाः सन्ति. वयं यथा इदानीम् ऊट् इति दृष्टवन्तः किल. अकारात् उकारे परे तत्र इतोपि एकम् अस्ति. सो मध्ये अत्र देयर इज वन मोर स्पेस व्हिच इज टेकन ऑफ बाय ऊट्. अवर्णाद् उकारे परे गुणः भवेत्, किन्तु तत्र पुनः वृद्धिः भवति. एवम् अग्रे वयम् इतोपि वृद्धिसन्धेः वार्तिकानि पठामः. तत्र सर्वत्रापि बहुत्र आदौ एकं विशालं राज्यं दत्त्वा तदनन्तरं किञ्चित् किञ्चित् स्वीकरोति पाणिनिः. आदौ सर्वम् उक्तम्. अवर्णाद् अचिपरे गुणः इति चेत् सर्वत्र गुणः वा न. तत्र मध्ये मध्ये there are special allocations, right? So say if you generally if you make a will and say okay, everything is for say my son, but there are some special endowments that I am making. So specific things, specific smaller regions are taken away. Whatever remains, that need not be specified. Yadyad avashishyate tatra sarvatra gunaha bhavati iti उत्सर्गापवाद व्यवस्था. इयमेव व्यवस्था व्याकरणे सर्वत्र आद्रियते. So it's one of the most important or key factors of how the sutras are structured. It is actually impossible to तत्र set theory मध्ये पश्यामः चेत् तत्र disjoint sets इति भवति. पृथक् पृथक् यत्र परस्परं सम्बन्धः एव नास्ति तथा वक्तुं प्रायः न शक्यते एव. यद्यपि वयं चिन्तयामः अस्तु अवर्णात् इक् अ प्लस इक् गुणः इति वक्तुं शक्यते इति आदौ भाति. यदा वृद्धिः अपवादः तत् विहाय सवर्णदीर्घं विहाय अ प्लस इक् इति गुणः इति, किन्तु तदपि न. यथा ऊट् भवति तत्र गुणः नास्ति, अपवादः अस्ति. अन्यत्र अक्षौहिणी अक्षौहिणी तत्र अपवादः अस्ति. उपऋच्छति उपार्च्छति तत्र अपवादः अस्ति. सर्वत्रापि एवम् अपवादाः भवन्त्येव. अतः व्याकरणशास्त्रे पृथक् पृथक् स्वातन्त्र्येण नियमाः न क्रियन्ते. एवम् उत्सर्गं सामान्यम् उक्त्वा तदनन्तरं विशिष्य अपवादाः उच्यन्ते. अपवादं सर्वं विज्ञाय यद् शिष्यते तत्र उत्सर्गः कर्तव्यः इत्येव नियमः. अस्तु, अग्रे गच्छामः. इतोपि इदानीं पूर्वं किं दृष्टम्? एकस्य उत्सर्गसूत्रस्य भिन्नानि अपवादसूत्राणि. गुणः आद्गुणः इति उत्सर्गसूत्रं, तत्र वृद्धिरेचि इति एकः अपवादः. अकस्सवर्णे दीर्घः सूत्रम् इतोपि न अधीतं. सवर्णदीर्घसन्धिं तु वयं जानीमः, तत्र सूत्रपाठे अग्रे आगच्छति. अकस्सवर्णे दीर्घः इति अग्रे सवर्णदीर्घस्य सूत्रं, तत् अपवादः भवति. किन्तु सो वन उत्सर्ग इक्वल्स वन अपवाद न.
So there is no one-on-one relationship. It is also not that one apavada is an apavada to only one utsarga. इत्युक्ते एकस्य उत्सर्गसूत्रस्य यथा भिन्नानि अपवादसूत्राणि भवन्ति एवं भिन्नानाम् उत्सर्गसूत्राणाम् एकम् अपवादसूत्रम् अपि भवति। इदमपि बहु प्रसिद्धम्, इदानीमेव दृष्टम्। अवर्णाद् अचिपरे गुणः इति उत्सर्गः, तत्र अवर्णाद् अवर्णे परे सवर्णदीर्घः इति सवर्णदीर्घः गुणस्य अपवादः। कस्मिन् अंशे? अवर्णस्य अंशे. So with relation to akara, savarna dirgha is an apavada to guna. Kintu savarna dirgha anyatrapi bhavati kila. Ivarnad ivarne pare savarna dirgha. Uvarnad uvarne pare savarna dirgha. Tatra kasya apavadaha iko enachi. Tadapi tadaiva drishtam. Samanyataha kimuchyate atra दोषः अस्ति। क्षन्तव्याहम्। इकः अचिपरे इको एणचि इत्यनेन, please make this correction if you have taken a printout. So इकः अचिपरे यण् भवति इति सामान्य सूत्रम्, किन्तु इकः सवर्णः इक् भवति चेत्, सो इ प्लस् इ, उ प्लस् उ, ऋ प्लस् ऋ, तत्र पुनः सवर्णदीर्घः भवति। तर्हि सवर्णदीर्घः गुणस्यापि अपवादः, यणः अपि अपवादः। अवर्णस्य अंशे सवर्णदीर्घः, गुणस्य अपवादः। इक्, इ उ ऋ ल् एतेषां विषये सवर्णे परे दीर्घः भवति इति यणः अपवादः। सो यण् इको एणचि इत्यपि उत्सर्गसूत्रम्, आद् गुणः इत्यपि उत्सर्गसूत्रम्, सवर्णदीर्घः उभयोः अपवादत्वेन कार्यं करोति। अतः अवर्णात् सवर्णे परे, अकारे परे सवर्णदीर्घः गुणं बाधित्वा भवति। इक् वर्णात् सवर्णे इक् वर्णे परे सवर्णदीर्घः यणादेशं बाधित्वा भवति। So it is an apavada to both yan and guna. अपि च एतावता स्पष्टं स्यात्। अत्र सर्वत्र किं दृष्टम्? उत्सर्गः अस्ति, अपवादः अस्ति। उत्सर्गः अपवादः इत्येतावदेव दृष्टम्, किन्तु तत्र पुनः इदानीम् अन्यदेकं पश्यामः। अवर्णात् अचिपरे गुणः इत्यस्ति, इदम् उत्सर्गसूत्रम्। ततः किमुक्तं? गुणस्य अपवादः। कः अपवादः दृष्टः? अवर्णात् एचि परे वृद्धिः। वृद्धिरेचि इत्यनेन वृद्धिः गुणस्य अपवादत्वेन उक्तः। इदानीम् अत्र पुनः एकः अपवादः, वृद्धेः अपवादः उच्यते। अग्रे उच्यते एङि पररूपम् इति सूत्रम् 6194। इदं सूत्रम् इतोपि न अधीतं, किन्तु अग्रे आगमिष्यति। एङि पररूपम् इत्यनेन किमुच्यते इति चेत् उपसर्गस्य अकारः अवर्णान्तात् उपसर्गात् एङादौ धातौ परे। यदि उपसर्गस्य अन्ते, यथा प्र इति उपसर्गः अस्ति, उपसर्गः कः इति अग्रे पठिष्यामः। सामान्यतः तु ज्ञायते, प्रतिष्ठते, आगच्छति इत्यादि उपसर्गाः धातोः पूर्वं भवति। इदानीम् अकारान्तः उपसर्गः अस्ति, एजादि धातुः अस्ति चेत्, प्र प्लस् एजते, सॉरी एङादि धातुः, एकारः ओकारो वा धातोः आदौ अस्ति, अकारः उपसर्गस्य अन्ते अस्ति, एतादृशम् अस्ति चेत् अवर्णान्ताद् उपसर्गात् एङादौ धातौ परे
पररूपं भवति। अयमपि एकादेशः एव पूर्वपरयोः स्थाने अ प्लस ए। सामान्यतः अस्माभिः किं ज्ञातम्? अ प्लस ए इति वृद्धिः इति ज्ञातम्। इदानीं तु अनेन किमुच्यते? यदि एषः अकारः उपसर्गे अस्ति, एकारश्च धातौ अस्ति, तर्हि किं भवति इति चेत् पररूपं। परं नाम पूर्वः परः, पूर्वः अकारः परः एकारः, एकारः उभयोः आदेशत्वेन भवति। प्र एजते प्रेजते, उप ओषति उपोषति इति पररूपसूत्रमस्ति। वृद्धेः अपवादः भवति। So pararupa is a further subset of vriddhi. So initially we said a plus ach is guna, but then if this is h, then we came to vriddhi. Now if the akara is in an upasarga and the ekara or okara is in a dhatu, tada kim bhavati? Tada एङि पररूपम् इति सूत्रेण वृद्धेः अपवादः पररूपं भवति। सो वृद्धिः गुणस्य अपवादः, पररूपं वृद्धेः अपवादः। So he is making smaller and smaller sets within the bigger set. Okay. एतावत् स्पष्टम्? अत्र अवगमने प्रश्नः अस्ति वा? एङादि धातु यस्य धातोः आदौ एकारः ओकारः वा अस्ति। ए ओङ्, एङ् इति प्रत्याहारः। यत्र धातुरूपस्य आदौ एकारः अथवा ओकारः अस्ति। एज् इति धातुः, एजते नाम कम्पते, टु शिवर् और शेक् इत्यर्थः। एवम् ओषति इत्यस्ति, ओषति इत्यस्य दहति इत्यर्थः, उषदाहे। So yatra dhatoh adau ekarah okarah va asti ityarthah. So again, what is an apavada? Yena na aprapte, yasmin avashya prapte. So you have A and you have B. So if B applies only in cases where A will definitely apply, then B is a apavada to A. Say, that is what I'm trying to show here. So if you have an avarnanta upasarga and an engadi dhatu, vriddhi can always apply, because avarnad echi pare vriddhihi iti samanyatah uktam. Saha upasargah va dhatuh va yat kimapi bhavatu vriddhihi bhavitum arhati. So vriddhau avashya praptayam पररूपम् आरभ्यते, अतः पररूपं वृद्धेः अपवादः। अवगतम्? यदि इदम् अवगतं तर्हि इदानीम् एत्येधत्यूट्सु इति सूत्रं किमर्थम् इति गतवर्गे यः प्रश्नः, तस्य उत्तरम् इदानीं लभ्येत। किमर्थम्? उदाहरणं किं दृष्टम्? उप एति। अस्माभिः दृष्टम् उदाहरणम् उप एति। अनन्तरं प्र एधते अथवा उप एधते इति उदाहरणं दृष्टम् किल? अत्र किमस्ति? आदौ किमस्ति? अवर्णात् अचिपरे गुणः। गुणः चिन्तयति अस्तु अवर्णः अस्ति, अज्वर्णः अस्ति, अतः अहं गच्छामि इति गुणः आगन्तुं प्रयतते। किन्तु वृद्धिः गुणस्य अपवादः। अवर्णाद् एचि परे वृद्धिः. So वृद्धि will ascertain its right and say, no, this is my place. Why? Because I don't have any other place. अपवादः व्याकरणशास्त्रे बलिष्ठः. It is the strongest. Apavada can overrule anything else. Okay, it is the strongest. If there is an apavada, the utsarga always has to give the right of way.
मार्गे चालनसमये वदन्ति किल इदानीं यथा कश्चित् somebody is coming downhill or uphill, there is a right of way. So here गुणस्य बहुत्र अवकाशः अस्ति, वृद्धिः तु निरवकाशः इत्यतः वृद्धिः एव बलवती। यदि गुणस्य वृद्धेः च परस्परं स्पर्धा भवति, वृद्धेः एव जयः भवति, अतः वृद्धिः आगच्छति। किन्तु तदनन्तरं किमस्ति, अवर्णान्तः उपसर्गः अस्ति, एङादिः धातुः अस्ति। You have an akaranta upasarga and an engadi dhatu. So what would happen actually? Engi pararupam ityanena pararupam vruddhim badhitva atra pararupasya prasaktihi asti. Pararupa is an apavada to vruddhi. अतः किं भवेत्? वस्तुतः एङि पररूपम् इत्यनेन अत्र पररूपं भवेत्। इदानीं पुनः अत्र पररूपस्य यत् टेरिटरी आसीत् तत्र पुनः वृद्धिनिमित्तम् एकं स्थानं कल्पयति पाणिनिः एत्येधत्यूट्सु. So you are seeing that it is going smaller, smaller, smaller. So initially you have no restrictions, any akara and any swara. Then we made a restriction in the para, that is it has to be specific swaras, a, o, I, o. Then we made a further restriction saying the a has to belong to an upasarga and the dhatu, there should be, the a has to belong to a dhatu. Now you are making a further very, very, very specific condition saying you have an akara and there are only two dhatus. From this pool of all engadi dhatus, यदि तत्र अष्टाध्यायी.com प्रति गच्छामः, तत्र धातुपाठे एङादि धातवः कति सन्ति इति द्रष्टुं शक्यते. So you can see here, it need not just be a dhatu also. वस्तुतः आदिवर्णः तत्र एकारादिः इति वक्तुं शक्यते. बहुत्र इकारादिः धातुः अस्ति चेदपि तत्र एकारादि रूपं भवति. एवं च बहवः भवन्ति अत्र. आदिवर्णः, एकारः, क्षम्यताम्, ओकारः धातवः सन्ति. एवं इकारादि उकारादि धातूनामपि एकारः ओकारः भवितुम् अर्हति. एते सर्वे धातवः यत्र सन्ति तत्र केवलं धातुद्वयम् एति एधति. इण् धातुः एध धातुः अस्ति चेत् तत्र पुनः वृद्धिः अपेक्ष्यते. अतः एत्येधत्यूट्सु इति विशिष्टं सूत्रं कृतमस्ति. Why generally actually there should have been vriddhi, but vriddhi would have been overruled by pararupa. So within the domain of pararupa there is a very small territory where we will still have vriddhi. Ataha etyedhatyutsu iti sutram pararupasya apavadattvena uktam. Tatra sutram pashyanti chet tadeva dattam asti. So इदानीं तत्र अवगमनं सरलं स्यात्. लघुसिद्धान्तकौमुदीं पश्यामः चेत् एत्येधत्यूट्सु कुत्र अत्र पररूपगुणापवादः इति भवेत्. सिद्धान्तकौमुद्याम् अस्ति प्रायः. वृद्धिरेकादेशः स्यात्. अत्र पररूपस्य एवं गुणस्य. अत्र एति एधति एतयोः अंशे वृद्धिः एत्येधत्यूट्सु इति सूत्रं पररूपस्य अपवादः. ऊट् इत्यत्र तु गुणस्य अपवादः. So it is an apavada. This sutra is an apavada to both pararupa and guna. ऊठः विषये गुणस्य अपवादः, एति एधति एतयोः विषये पररूपस्य अपवादः. अतः एत्येधत्यूट्सु इति अपवादसूत्रं भवति. एकारः ओकारः किमर्थम् आदिवर्णाः इति चेत्
तथैव सूत्रे तथैव अस्ति एङि पररूपम् एङि इति धातोः विशेषणम् अतः एङादौ धातौ परे इत्येव सूत्रस्य अर्थः गुणः गुणस्य अपवादः वृद्धिः वृद्धेः अपवादः एङि पररूपम् तस्य अपवादत्वेन एत्येतत्युट्सु इति वृद्धिः भवति okay so it is a structure so somebody has made a very beautiful point I'm very happy that she has captured it because many times it takes like several years to understand यदा वयं पठामः अध्ययनं कुर्मः आदौ उत्सर्गस्य अध्ययनं कृत्वा तदनन्तरम् अपवादस्य एवं क्रमेण सामान्यतः अध्ययनं क्रियते ज्ञातुम् आदौ उत्सर्गः अनन्तरम् अपवादः किन्तु यदा वयं कार्यं कुर्मः you have to go from the apavada to the utsarga so if there is possibility of apavada the apavada will come first so while applying you should always go in the reverse order so the inner so that means you have to go from the innermost to the outermost layer while doing sandhis exactly tat bahu mukhyam bhavati avagantum sakshat tatra किं तदेव तदर्थमेव अस्माकं गतवर्गे प्रश्नः आगतः किम् एत्येतत्युट्सु इति किमर्थं वृद्धिः एव अस्ति किल इति किमर्थम् अत्र उत्सर्गः अस्ति एङि पररूपम् इति उत्सर्गः न ज्ञायते चेत् एत्येतत्युट्सु इति किमर्थम् इति ज्ञातुं न शक्नुमः अतः यदा पठामः उत्सर्गः ओ एषः तस्य अपवादः एषः तस्य अपवादः इति ज्ञानवेलायाम् आदौ उत्सर्गः अनन्तरम् अपवादः इति पठनं क्रियते किन्तु कार्यं कर्तुं यदा प्रवृत्ताः first thing you have to apply wherever possible is the apavada if it is not possible then only you can go to the utsarga okay okay ha idanim agre kechana prashnaः तत्र बहुभिः पृष्टाः अपि केचन अंशाः उत्सर्ग अपवादस्य विषये इदं पुनः बहुभिः पृष्टं पूर्वं परम् अपवादसूत्रम् उत्सर्गात् पूर्वमपि भवितुमर्हति अनन्तरमपि it is not necessary that the apavada should be after utsarga in the ashtadhyayi ashtadhyayam sarvada उत्सर्गसूत्रम् आदौ भवति अपवादसूत्रम् अनन्तरं भवति इति नास्ति यथा अत्रैव दृष्टं गुणः पूर्वमस्ति अपवादः वृद्धिरेचि इति अनन्तरमस्ति किन्तु एङि पररूपम् इति उत्सर्गसूत्रम् अनन्तरमस्ति इट इज लेटर इट इज 94 एत्येतत्युट्सु इति अपवादसूत्रं तु पूर्वमेव अस्ति 89 अतः अपवादसूत्रम् उत्सर्गात् पूर्वमपि भवति परमपि भवति अष्टाध्याय्याम् तत्र एवमेव भवेदिति नास्ति अपि च अपवादसूत्रं समीपे अपि भवति दूरे अपि उत्सर्गमुक्त्वा झटिति अथवा तत्समीपे एव अपवादः भवेत् इति कोऽपि नियमः नास्ति यथा आद्गुणः वृद्धिरेचि झटिति अस्ति 87 88 सर्वत्र तथा न इको एणचि इति 77 अपवादः सवर्णदीर्घः 101 दूरे अस्ति एतावदेव न इको एणचि इत्यस्यैव अन्यः अपवादः अस्ति अचिष्णुधातुभ्रुवां युवोर्यङुवङौ इति तत्सूत्रं तु षष्ठाध्यायस्य चतुर्थपादे कुत्रापि अस्ति okay so this is 6-1 अचिष्णुधातुभ्रुवाम् is 6-4 अतः अष्टाध्याय्याम् एकस्मिन् एव प्रकरणे उत्सर्गः अपवादः भवेत् इत्यपि नास्ति समीपे भवेत् पूर्वं भवेत् परं भवेत् इत्यादि किमपि नास्ति the only determining factor is येन नाप्राप्ते अवश्य प्राप्तिः is the nimitta for a sutra completely enveloped by another sutra तथा अस्ति चेत् तद् अपवादसूत्रम् इत्युच्यते तत्र नियमः नास्ति एतदेकम् अस्ति अत्र स्टार् एतादृशं शास्त्रे बहुत्र भवति
पूर्वमपि भवति परमपि भवति किन्तु कुत्र अस्ति इत्याधारेण कदाचित् it makes a difference. It is not that it will not make a difference. If the exception is given before utsarga, or if it is placed in between two utsargas, or if it is placed after an utsarga. So tatha tredha bhavati. Purve apavadaha, madhye apavadaha, anantaram apavadaha. इति त्रेधा भवति अपवादाः अपवादसूत्राणि सामान्यतः उत्सर्गसूत्रा अनन्तरं भवन्ति किन्तु कदाचित् द्वयोः उत्सर्गसूत्रयोः मध्ये अपवादः भवति कदाचित् तु उत्सर्गसूत्रात् पूर्वमेव अपवादसूत्रं भवति कुत्र अस्ति इति आधारेण कदाचित् भेदः भवति there are some cases where it will have an effect in deciding which one it will overrule, etc. But in general, it can be anywhere. न भवेद् इति नास्ति यत्र कुत्रापि भवितुम् अर्हति इति ज्ञातव्यम् एते विशिष्टाः अंशाः अग्रे यथा पठामः तदा जानीमः इदानीं तद्विषये चिन्ता मास्तु एतावदेव ज्ञातव्यम् पूर्वं वा परं वा भवति समीपे वा दूरे वा भवति अपि च एकं सूत्रं स्वीकृत्य इदम् उत्सर्गसूत्रं वा अपवादसूत्रं वा इति पृच्छ्यते चेत् किं वक्तव्यम् एकमेव सूत्रं कदाचित् उत्सर्गसूत्रम् अपि भवति अपवादसूत्रम् अपि भवति सो इट इज अ रिलेटिव एंटिटी यथा सवर्णः इत्यत्र समानं स्थानं प्रयत्नः सो कस्य अयं सवर्णः इति वर्णद्वयं तत्र अपेक्ष्यते एवम् अत्रापि सूत्रद्वयम् अपेक्ष्यते अनयोः मध्ये कः उत्सर्गः कः अपवादः यथा इदानीमेव दृष्टम् आद्गुणः इति उत्सर्गसूत्रं तद्दृष्ट्या वृद्धिरेचि इति अपवादसूत्रं किन्तु वृद्धिरेचि एङि पररूपम् इति सूत्रद्वयं पश्यामः चेत् वृद्धिरेचि इति उत्सर्गः एङि पररूपम् इति अपवादः so वृद्धिरेचि is there in both it is an apavada to adgunah and it is the utsarga for एङि पररूपम् समानरीत्या एङि पररूपम् इति एत्येधत्यूट्सु इति सूत्रदृष्ट्या उत्सर्गसूत्रम् वृद्धिरेचि इति सूत्रदृष्ट्या तु अपवादसूत्रम् सो वृद्धेः एव अपवादः अपि उत्सर्गः अपि अतः एकमेव सूत्रं स्वीकृत्य अयम् उत्सर्गः वा अपवादः वा इति वक्तुं न शक्यते कस्य सूत्रस्य दृष्ट्या in relation to which sutra so relative exception so in relation to adgunah vruddhirechi is an exception okay एतत् सर्वं ज्ञात्वा वयं किं पठामः किं जानीमः अष्टाध्यायी सूत्राणि स्वतन्त्रनियमाः न it is not an independent rule so if I say adgunah what does adgunah say avarnad achipare gunah you cannot go and apply that sutra even if you have understood the sutra fully you cannot apply it without understanding all the relevant apavadas okay so sarvada sutranam jalam अथवा network एव ज्ञातव्यं भवति तथा एव वस्तुतः अष्टाध्यायी निर्मिता अत एव एषु दिनेषु किं कम्प्यूटेशनल लिंग्विस्टिक्स इत्यादिषु अष्टाध्याय्याः संरचना अत्यन्तं मुख्या किमर्थमिति चेत् एतादृशं तत् एतादृशमेव प्रोग्रामिंग मध्ये अपि कुर्वन्ति नियमः भवति तस्य अपवाद नियमाः भवन्ति कॉन्फ्लिक्ट रेजोल्यूशन द्वयोः सूत्रयोः मध्ये उभयोः अवकाशः अस्ति चेत् किं करणीयम् इत्यादि सर्वा अपि व्यवस्था अष्टाध्याय्याः संरचनायामेव महर्षिणा पाणिनिना कल्पिता अस्ति एवञ्च सूत्राणां पदं ज्ञातुम् अन्यसूत्राणाम् अपेक्षा अस्ति एतद् वयं जानीमः अनुवृत्तिः यथा आद्गुणः इति सम्पूर्णसूत्रं न अचि इति अनुवर्तते
एकः पूर्वपरयोः इति अधिकारः अस्ति, संहितायाम् इति अधिकारः अस्ति। एवं च सर्वाणि पदानि ज्ञातुमपि अन्यसूत्राणाम् अपेक्षा भवति। एवमेव कार्यव्याप्तिः, आद्गुणः इत्यत्र सर्वाणि पदानि ज्ञातानि, तथापि कुत्र कुत्र आद्गुणः इत्यस्य प्रसक्तिः भवति इति ज्ञातुम् अपवादसूत्राणां ज्ञानम् अपि अपेक्षितं भवति. So it is always the whole network which works together. We are trying to learn step by step. See, if you have a network, samagram एकदा एव पठितुं न शक्नुमः. अतः वयं किं कुर्मः, एकैकम् अंशं स्वीकृत्य पठामः, किन्तु यथा यथा अधिकं पठामः तथा तथा तत् नेटवर्क अस्माकं मनसि अस्माभिरेव निर्मातव्यम्. It's like you building any building blocks you have. So you have to take the blocks, fit it. You cannot have the blocks separate and understand. You have to fit it to their place. Anytime a new sutra comes, tat kutra fit bhavati iti janimah chet, yatha yatha vayam vyakaranam pathamah tatha tatha asmakam jnanamapi vardhate. So it is only when we understand that we are building a network. We are not understanding individual sutras. Prithak prithak sutram iti na sutrani militva paraspara sambandhaha katham bhavati. Tatra kasya kutra kasya karyam bhavati iti janimah chet tada eva vyakaranasya सम्यक् ज्ञानं भवति. एकस्मिन् काले न भवति, एकस्मिन् वर्गे वा षण्मासेषु वा न भवति, यतोहि तस्य व्याप्तिः महदस्ति. प्रायः पूर्वमपि उक्तं, किम् अष्टाध्यायी पुस्तकं वयं पश्यामः चेत् केवलं सूत्रपाठः इति चेत् प्रायः it is less than 100 pages, 100, not even A4, so half A4 pages. So अत्यन्तं लघु अस्ति अष्टाध्यायी सूत्राणि इति, किन्तु तेषाम् अध्ययने बहवः विद्वांसः पूर्णं जीवनमेव यापयन्ति. किमर्थमिति चेत् तत्र एवं किम् अल्पाक्षरम् असन्दिग्धं सारवद् विश्वतोमुखम्. तत्र असन्दिग्धं कदा भवति, एतत् सर्वं वयं जानीमः चेत्, सूत्राणि ज्ञात्वा परस्पर सम्बन्धं ज्ञात्वा सर्वं जानीमः चेत् तत्र असन्दिग्धता ज्ञायते. तत्पर्यन्तमपि सन्देहाः भवन्त्येव, किन्तु सूत्राणां वैशिष्ट्यम् इदमस्ति इति ज्ञात्वा पठामः चेत् अग्रे गन्तुं शक्नुमः. Okay. अस्तु. केचन प्रश्नाः सन्ति. समयः किञ्चिदस्ति, अतः पश्यामः. In the Sandhi app, Adgunaha Vriddhirechi only used. सामान्यतः अध्ययनकाले तावदेव गुणसन्धिः इत्युक्ते तावदेव अधीयते, वृद्धिसन्धिः इत्युक्ते तावदेव अधीयते. तत्र विशिष्टाः नियमाः अस्माभिः नाधीयन्ते. अतः बाल्ये अथवा प्राथमिकपाठे तु गुणसन्धिः इत्युक्ते केवलम् आद्गुणः, वृद्धिसन्धिः इत्युक्ते केवलं वृद्धिरेचि इत्येव. किन्तु अधुना तु लघुकौमुद्यामेव वृद्धिसन्धेः प्रायः 4 सूत्राणि सन्ति, अथवा सूत्रत्रयं, बहूनि वार्तिकानि सन्ति. इतोपि अग्रे गच्छामः चेत् इतोपि नियमाः सन्ति. कस्मिन् स्तरे वयम् अध्ययनं कुर्मः इति दृष्ट्वा एव तत्र उच्यते. Are all vidhi sutras in Ashtadhyayi either utsarga or apavada? तथा नास्ति इत्युक्ते सर्वेषामपि सूत्राणाम् अपवादः भवेदेव इति नास्ति नियमः. भवेदेव इति नास्ति, भवितुम् अर्हति इत्येव. Can an apavada be apavada to more than one sutra? आम्, अस्माभिः दृष्टं किल अत्र अकसवर्णे दीर्घः इति. इको एणचि इत्यस्यापि अपवादः, आद्गुणः इत्यस्यापि अपवादः. तस्मिन् अंशे अकारांशे गुणस्य अपवादः, इकारांशे यणः अपवादः इति. So if a sutra has multiple
things where it can operate, it can be an apavada to two different aspects. Similarly, etyedhat yutsu ityapi gunasyapi apavadah pararupasyapi apavadah. Ayamekah prashnah. If apavada sutra is too far apart, how do we know whether that apavada is pertaining to that utsarga sutra? Artham jnatva eva jnatavyam. So, is there any technique to associate a given utsarga and its associated apavadas? Nasti kutrapi evam na uchyate. इत्युक्ते अस्य उत्सर्गस्य एते सर्वे अपवादाः अथवा अस्य अपवादस्य एते उत्सर्गाः इति पृथक् एतावता तु कुत्रापि रेडिमेड न लभ्यते. यथा यथा वयम् अध्ययनं कुर्मः एकं नूतनं सूत्रं यथा भवद्भिरेव पृष्टं गतवर्गे यदा मया एत्येतत् युट्सु इति पृष्टम् इति पाठितं तदा बहुभिः झटिति पृष्टं किमर्थम् इदं, यतोहि पूर्वमेव वृद्धिः अस्ति किल, तर्हि इदं किमर्थम् उच्यते. अतः उत्सर्गः ज्ञायते चेत् तत्र प्रश्नः आगच्छति, तदा अस्य अपवादः. एवमेव इदानीं तत्र अचिष्णुधातु भ्रुवाम् इत्यस्ति, अत्र यण् भवेत् किल इति यदा मनसि आगच्छति अस्तु अयम् अपवादः इति ज्ञायते. So is there a list of apavada sutras? No, as far as I know, it's not. Okay. So aparaha prashnaha, is in dhatu also considered as an engadi dhatu? Tatra yada vayam vadamaha engadi iti mula dhatuhu eva bhaved iti na tad rupam. So the rupa should start with eng. Yatha eti iti अत्र धातुत्वम् अस्ति. वयं यथा पठामः तत्र इण् धातुः चेदपि इकारस्य स्थाने एकारः आदेशः कृतः, अतः अत्रापि धातुः अस्ति, एकारः आदौ अस्ति. तावदस्ति चेद् अलम्. मूलधातौ एव एकारः भवेत् इति नियमः नास्ति. Can you give any example for एङि पररूपम् only without एत्येतत् युट्सु? तत्र प्र एजते इति यत्र दत्तं. वयं वस्तुतः एङि पररूपम् इति अग्रिमाध्याये पठामः, किन्तु प्र एजते इति अस्ति. एजते नाम कम्पते, सो शिवर्स् इत्यर्थः. अत्र एङि पररूपम् इत्यनेन पररूपं भवति प्रेजते, बिकास् इदम् इण् अपि न एध धातुः अपि न, अत्र पररूपं भवति. There is one question on the placement of sutras. Tadvishaye anantaram pathamaha. So there is another way of conflict resolution in the Ashtadhyayi. Yatra apavadatvam nasti. When there are two independent sutras, okay, yatra apavadatvam nasti, tada ekasmin pradeshe ubhayoho pravrittihi bhavati chet tatra katham nirnayah ityatrapi niyamaha santi. Tadvishaye agre pathishyamah. त्रिपाद्याम् उत्सर्गापवादस्य विषये कैश्चित् पृच्छ्यते. इदानीं तत्र गन्तुं न इच्छामि, किन्तु त्रिपाद्यामपि उत्सर्गापवादव्यवस्था अस्ति. उत्सर्गापवादव्यवस्था इस् स्ट्राङ्गर् दान् पूर्वत्र सिद्धम्. अतः त्रिपाद्यामपि यदि अपवादसूत्रम् अस्ति तर्हि तत् असिद्धं न भवति. अपवादः उत्सर्गं बाधत एव. अपवाद इस् द स्ट्राङ्गेस्ट् thing in the Ashtadhyayi. यदि अपवादत्वम् अस्ति तर्हि प्रायः अन्यत् सर्वमपि गच्छति, अपवादसूत्रस्यैव प्रवृत्तिः भवति. अतः त्रिपाद्यामपि उत्सर्गापवादभावः भवति. Okay, so there are a couple of very interesting questions. I will take them separately just because I don't want to confuse those who are listening to this for the first time. So प्रथमवारं यदा पठन्ति तदा एतत्, किन्तु केचन प्रश्नाः उत्तमप्रश्नाः सन्ति, अहम् उत्तरं दास्यामि. Okay. So are these rules independent of what type of pratyaya we use? Atra pratyayasya विषये तु इदानीं सन्धिसूत्रेषु किमपि द्रष्टव्यं नास्ति. अस्तु, अत्र वयं समापयामः. इतोपि केचन प्रश्नाः सन्ति.
गत्वा पुनः एतद्विषये पठन्तु किन्तु अहमपि दृष्ट्वा I am sorry I have not updated the question answer sheet I think for this chapter we have had already 3 or 4 classes so I will update it very soon. Okay. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्. नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्. I'm sorry, I just wanted to mention one point. So the exercise, atra these are only descriptive type. So you can explain either in English or Sanskrit. I just want to know if you have understood the concept. Atah uttaram लेखितुं प्रयत्नं कुर्वन्तु. उत्सर्गः अपवादः उत्सर्गः नाम कः अपवादः कः इति सोदाहरणं. सवर्णदीर्घः कयोः अपवादः इति. तृतीयम् अत्र मया एव वस्तुतः प्रथमवारं न लक्षितं दोषः कृतः आसीत्. पूर्वं यद्दत्तं तत्र वृद्धिरादैच् इति उत्सर्गसूत्रं वा अपवादसूत्रं वा इति पृष्टं. संज्ञासूत्रं तत् तत्र उत्सर्गापवादभावः नास्ति. So वृद्धिरेचि इति सूत्रस्य विषये एव प्रष्टुं विवक्षा आसीत्. So please change the exercise question. It is about वृद्धिरेचि, not वृद्धिरादैच्.